వెల్కమ్ టు ఈపీజీ పాఠశాల. ఈపీజీ పాఠశాలాయాः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि. अहं श्रीपादसुब्रह्मण्यः. अद्य हलोनन्तरः संयोगः इति सूत्रविषये प्रथमः पाठ्यांशः मया अध्याप्यते. तत्र केचन अंशाः अस्मिन् पाठ्यांशे प्रस्तूयन्ते. अस्य पाठ्यांशस्य मुख्याः अंशाः एवं वर्तन्ते. प्रथमतः हलोनन्तरः संयोगः इति सूत्रस्य सामान्यतः अर्थः भवतां सर्वेषां सौकर्याय विव्रियते. अनन्तरं सूत्रे यः अनन्तरः इति शब्दः वर्तते तस्य कः विग्रहः इति निरूप्यते. एवं संयोगसंज्ञायां सहवचनं यथान्यत्र इति वार्तिकस्य अर्थः विव्रियते. हलोनन्तरः संयोगः इति सूत्रे सहवचनं कर्तव्यमिति वार्तिककाराणाम् आशयः. यदि सहवचनं न क्रियते कः दोषः भवति इति तत्र निरूप्यते. एवं एकैकस्य हलः संयोगसंज्ञायाः प्रसक्तिः भवति. यदि सहवचनं न स्यात् तर्हि निर्यायात् निर्वायात् इत्यादौ कीदृशः दोषः भवति इति निरूप्यते. एवं प्रत्येकं हलः संयोगसंज्ञायामपि कश्चन दोषवारणप्रकारः निरूप्यते. एवं रीत्या सहग्रहण प्रत्याख्यानं यद्भाष्ये निरूपितं तत् विव्रियते. अत्र प्रत्येकं वाक्यपरिसमाप्तिन्यायः, समुदाये वाक्यपरिसमाप्तिन्यायश्च दृष्टान्तप्रदर्शनपूर्वकं निरूप्यते. अनन्तरं बहूनामानन्तर्ये बहूनामेव हलां संयोगसंज्ञा यदि स्यात् तर्हि कः दोषः भवति इति निरूप्यते. अतः तद्दोषवारणाय बहूनां हलाम् आनन्तर्ये द्वयोः हलोः संयोगसंज्ञा अभ्युपगम्यते. यदि द्वयोः हलोः संयोगसंज्ञा अभ्युपगम्यते तदा इन्दिद्रीयषति इत्यत्र कश्चन दोषः आशङ्क्यते, सोऽपि दोषः वार्यते. इदानीम् अस्मिन् उपोद्घाते हलोनन्तरः संयोगः इति सूत्रस्य सामान्यतः अर्थः प्रथमं विव्रियते. तत्र अज्भिः अव्यवहिताः हलः संयोगसंज्ञाः स्युः इति तत्र सिद्धान्तकौमुद्यां सूत्रस्य अर्थः प्रतिपादितः. सः अर्थः पुनः इदानीम् अत्र विव्रियते. अनन्तरं हलोनन्तरः संयोगः इति सूत्रे अनन्तरः इत्यस्य कीदृशः विग्रहः प्रदर्शनीयः इति निरूप्यते. अविद्यमानम् अन्तरं येषां ते अनन्तराः इति वा, अविद्यमाना अन्तरा येषां ते अनन्तराः इति वा, तत्र विग्रहद्वयं प्रदर्श्य प्रथमविग्रहे कः विशेषः, द्वितीयविग्रहे कः विशेषः इति निरूप्यते. एवं हलोनन्तरः संयोगः इति संयोगसंज्ञायां सहग्रहणं कर्तव्यमिति यद् वार्तिककारेण उक्तं तदत्र निरूप्यते. यदि सहग्रहणं न क्रियते तर्हि एकैकस्य हलः संयोगसंज्ञा भवेत् इति दोषः प्रदर्श्यते. एकैकस्य हलः संयोगसंज्ञायां कः दोषः इति किञ्चित् संक्षेपेण मया उच्यते. निर्यायात् निर्वायात् इत्यादौ तत्र रेफ यकारयोः तत्र संयोग संज्ञा भवति। यदि सहग्रहणं न स्यात्
यदि एकैकस्य हलः अपि संयोगसंज्ञा स्यात् तर्हि यकारस्यापि संयोगसंज्ञा स्यात्। तदानीं या धातोः वा धातोश्च संयोगादित्वात् वान्यस्य संयोगादेः इति सूत्रेण एत्व प्रसक्तिः दोषः अत्र आपाद्यते। यथा ग्लायात् ग्लेयात् इत्यत्र एत्वं विकल्पेन प्रवृत्तं तथैव निर्यायात् निर्वायात् इत्यत्रापि एत्वापत्तिः दोषः इति उच्यते। सः दोषः प्रकारान्तरेणापि अत्र वार्यते, अतः सहग्रहणं प्रत्याख्यातम्। एवं बहूनां हलाम् आनन्तर्ये बहूनामेव हलां यदि संयोगसंज्ञा स्यात् तर्हि कः दोषः इति अत्र उच्यते। तत्र एकम् उदाहरणं संक्षेपेण अहं वदामि। मस्ज् धातोः तृच् प्रत्यये नुमागमे मङ्क्ता इति रूपं भवति। तत्र नुमागमे कथं भवति? म नु सु जु इत्येवं भवति। तत्र बहूनां हलाम् आनन्तर्ये बहूनामेव यदि संयोगसंज्ञा स्यात् तर्हि नकार सकार जकाराणां समुदायस्यैव संयोगसंज्ञा स्यात्। सकार जकारयोः संयोगसंज्ञा न स्यात्। संयोगसंज्ञायाः अभावे स्कोस् संयोगाद्योरन्ते च इति सूत्रेण सकारस्य लोपो न स्यात्। अयं दोषः यदि बहूनामेव हलां संयोगसंज्ञा स्यात् तर्हि अयं दोषः प्रसज्येत इति उच्यते। अस्य एवं रीत्या अन्येपि दोषाः अत्र अस्मिन् सन्दर्भे उच्यन्ते। तेषां दोषाणां वारणाय द्वयोः संयोगसंज्ञा अभ्युपगम्यते। यदि द्वयोः संयोगसंज्ञा अभ्युपगम्यते तर्हि इन्दिद्रीयषति इत्यत्र कथं द्रि इत्यस्य द्वित्वं स्यात् इति दोषः आपाद्यते। तस्य दोषस्य वारणञ्च उपपाद्यते। हलोऽनन्तरा संयोगः। हलः अनन्तराः संयोगः इति पदच्छेदः। अनन्तराः इत्यस्य अव्यवहिताः इति सामान्यतः अर्थः अस्माभिः उच्यते। परन्तु तत्र समासः कथं कर्तव्यः इति विषयः इदानीं विचार्यते। अविद्यमानम् अन्तरं येषाम् अनन्तराः इति वा अविद्यमाना अन्तरा येषाम् अनन्तराः इति वा इति। तत्र अविद्यमानः पुत्रः यस्य सः अपुत्रः इतिवत् नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इति वार्तिकेन बहुव्रीहि समासः विद्यमानशब्दस्य लोपः तत्र यथा उक्तः एवमेव अत्रापि तेनैव वार्तिकेन बहुव्रीहि समासः विद्यमानशब्दस्यापि लोपः भवति। इदानीम् अविद्यमानम् अन्तरं येषान्ते अनन्तराः इति यद्युच्यते अन्तरं नाम वर्णशून्यकालः इत्यर्थः। अविद्यमानः तादृशकालः येषां वर्णानां ते अनन्तराः इत्यर्थः लभ्यते। द्वितीयविग्रहे अविद्यमाना अन्तरा इत्युक्तौ मध्ये इत्यर्थः। मध्ये ये वर्णाः अविद्यमानाः भवन्ति येषां वर्णानां मध्ये अन्ये वर्णाः अविद्यमानाः भवन्ति तेषां संयोगसंज्ञा इत्यर्थः लभ्यते। इदानीं यदि प्रथमपक्षः स्वीक्रियते अविद्यमानम् अन्तरं वर्णशून्यकालः येषामिति विग्रहः यदि स्वीक्रियते तर्हि अप्सु इति पदपाठे अप्सु अप्सु इति पकारसकारयोः मध्ये कश्चन अर्धमात्राकालः मध्ये व्यवधानरूपेण वर्तते। अतः अनयोः पकारसकारयोः मध्ये विद्यमान एव वर्णशून्यकालः, अविद्यमानः नास्ति। एवञ्च अविद्यमानः वर्णशून्यकालः येषामित्युक्तौ पकारसकारौ
ग्रहीतुं न शक्येते। अतः पकारसकारयोः संयोगसंज्ञा न स्यात्। यदि अविद्यमाना अंतरा येषामिति विग्रहः स्वीक्रियते तर्हि अंतरा इत्यस्य मध्ये इत्यर्थः। मध्ये अविद्यमानाः वर्णाः इत्यर्थः। इदानीम् आधेयस्य वर्णस्यैव अविद्यमानत्वम् उच्यते, न तु अधिकरणस्य कालस्य अविद्यमानत्वम् इदानीं नोच्यते। एवञ्च किं भवति, अविद्यमानम् अन्तरं येषान्ते इति विग्रहे अत्र दोषः प्रसज्यते। अप्सु इत्यत्र पकारसकारयोः संयोगसंज्ञा न स्यात्। अविद्यमाना अंतरा येषामिति विग्रहे तु पकारसकारयोः मध्ये केऽपि वर्णाः न सन्ति। तत्र आधेयस्य वर्णस्यैव निषेधः कृतः, न तु अधिकरणस्य कालस्य। अतः कालेन व्यवधानसत्त्वेपि न दोषः द्वितीय विग्रहे। एवञ्च प्रथमपक्षः स्वीक्रियतां वा द्वितीयपक्षः स्वीक्रियतां वा इत्युक्तौ भाष्यकारैः तत्र द्वितीयपक्ष एव स्वीक्रियतामिति प्रथमतः उक्तम्। एवञ्च अविद्यमाना अंतरा येषामिति विग्रहे अप्सु इत्यत्र अप् सु इति पदपाठे पकारसकारयोः संयोगसंज्ञा सिद्ध्यति इति। वस्तुतः प्रथमपक्षेपि दोषो नास्ति इति भाष्यकारैः उक्तम्। कुतः इत्युक्तौ तर्हि अप्सु इत्यत्र पकारसकारयोः पदपाठे संयोगसंज्ञा न स्यात् इति यः दोषः आशङ्कितः तत्र समाधानमिदमुक्तं भाष्यकारैः, नैव दोषः न प्रयोजनम् इति। अत्र इष्टापत्यापरिहारः अयम्। अत्र पकारसकारयोः संयोगसंज्ञायाः सत्त्वेपि असत्त्वेपि न दोषः। तत्र पकारसकारयोः संयोगसंज्ञायाः अभावे किं भवति, संयोगे गुरु इति सूत्रेण अकारस्य गुरुसंज्ञा न स्यात्। मा भूत् गुरुसंज्ञा, को दोषः इत्युक्तौ एवं वदेत् पूर्वपक्षी, गुरोनृतोऽनन्त्यस्याप्येकैकस्य प्राचामिति तत्र प्लुतत्वं न स्यादिति। मा भूत्, कुतः तत्र दूराद्धूते एव तदानीं तादृशस्य प्रयोगः वर्तते। इदानीम् अप्सु इति अधिकरणशक्तिप्रधानः अयं शब्दः। दूराद्धूतत्वं तत्र संभावितमेव नास्ति। अतः तत्र संयोगसंज्ञायाः अभावेपि गुरुत्वाभावेपि प्लुतत्वाभावेपि न कोऽपि दोषः इति कृत्वा तत्र संयोगसंज्ञायाः अभावेपि न कापि क्षतिः इति कृत्वा अविद्यमानम् अन्तरं येषान्ते अनन्तराः इति विग्रहोऽपि कर्तुं शक्यते इति भाष्यकाराणाम् आशयः। संयोगसंज्ञायां सहवचनं यथान्यत्र इति वार्तिकम्। वार्तिकस्य अयमर्थः, हलोऽनन्तरः संयोगः इति संयोगसंज्ञाविधायकसूत्रे सहवचनं कर्तव्यम्। नाम हलोऽनन्तरः संयोगः सः इति सूत्रं कर्तव्यम् इति वार्तिककाराणाम् आशयः। यथान्यत्र इत्यपि वर्तते वार्तिके। अन्यत्रापि यत्र सहभूतानां समुदितानां संज्ञा अभिमता अथवा कार्यं किंचित् कार्यम् अभिमतं तत्र सहग्रहणं क्रियते सूत्रकारैः। यथा सहसुपा इति सूत्रे सहग्रहणमस्ति। एवमेव उभयभ्यस्तं सः इति उभयभ्यस्तम् इत्यत्र समुदितयोः द्वयोः धातु स्वरूपयोः अभ्यस्तसंज्ञासिद्ध्यर्थं तत्र भाष्ये उभयभ्यस्तं सः इत्युक्तम्। एवञ्च तत्र तत्र यथा सहग्रहणम् उपात्तम् एवमेव समुदितानां संयोगसंज्ञासिद्ध्यर्थं सहग्रहणं कर्तव्यम्। अत्र एकः दृष्टान्तः अस्ति। वृद्धिरादैच् इति सूत्रम् अस्ति। आकारस्य ऐकारस्य औकारस्य च अनेन सूत्रेण वृद्धिसंज्ञा विहिता। तत्र एकैकस्य वर्णस्य वृद्धिसंज्ञा भवति, न तु आकार ऐकार औकाराणां समुदायस्य। तत्र यथा एकैकस्य वृद्धिसंज्ञा भवति एवमेव यत्र बहूनां हलां
सन्निवेशः भवति तत्रापि एकैकस्य हलः संयोगसंज्ञा स्यात्। तद्वारणार्थं सूत्रे हलोऽनन्तरात् संयोगः इति सूत्रे सहग्रहणं कर्तव्यम्। सहग्रहणे कृते सति तेषां हलाम् अथवा तयोः हलोः यः समुदायः तस्यैव संयोगसंज्ञा भवति, प्रत्येकं संयोगसंज्ञा न भवति। यदि एकैकस्य हलः संयोगसंज्ञा स्यात् तर्हि को दोषः इत्युक्तौ उच्यते। निर्यायात् निर्वायात् इत्यादौ दोषः इत्युच्यते। एकमुदाहरणम् अहं निरूपयामि। निरुत्युपसर्गपूर्वक या धातोः आशीर्लिङि तिप्रत्यये इकारलोपे यासुट्परस्मैपदेषु उदात्तो ङिच्चा इति सूत्रेण यासुडागमे, सुट्तिधो हि सूत्रेण सुडागमे, स्को संयोगाद्योरन्ते च इति सूत्रेण सकारद्वयस्य लोपे निर्यायात् इति जाते। अत्र रेफयकारो द्वौ हलौ वर्तेते, अनयोः संयोगसंज्ञा वर्तते, तत्र न कापि अनुपपत्तिः। परन्तु अत्र प्रत्येकमपि यदि संयोगसंज्ञा स्यात् तर्हि यकारस्यापि संयोगसंज्ञा स्यात्, रेफस्य संयोगसंज्ञा स्यात्, यकारस्यापि संयोगसंज्ञा स्यात्। एवं निर्वायात् इत्यत्र वकारस्यापि संयोगसंज्ञा स्यात्। संयोगसंज्ञायां धातोः संयोगादित्वं स्यात्। संयोगादित्वे वान्यस्य संयोगादेः इति सूत्रेण विकल्पेन एत्वापत्तिः दोषः। निर्येयात् इत्यपि रूपं स्यात्। तत्र ग्लायात् ग्लेयात् इत्यत्र ग्ला इत्यस्य यथा संयोगादित्वम् एवमेव या इत्यस्यापि संयोगादित्वात् विकल्पेन एत्वापत्तिः दोषः। एवं एकैकस्य हलः संयोगसंज्ञायां संहृशीष्टा इत्यत्रापि ऋतश्च संयोगादेः इति सूत्रेण लिङः अत्र सीयुटः इडागमापत्तिः दोषः। तथा हि सम् इत्युपसर्गपूर्वक हृधातोः आशीर्लिङि आत्मनेपदतप्रत्यये सीयुडागमे सुडागमे सं हृ सीयु सुता इति जाते यकारस्य लोपोव्योर्वल् इति सूत्रेण लोपे सीस्ता संहृ सीस्ता इति जाते सकारद्वयस्य षत्वे ष्टुत्वे संहृशीष्टा इति रूपं भवति। अत्र मकार हकारौ द्वौ हलौ वर्तेते। मकारः सम् इत्युपसर्गगतः, हकारः हृ इति धातौ वर्तमानः। एवञ्च मकार हलौ द्वौ हलौ वर्तेते। अनयोः मकार हकारयोः मध्ये मकारस्य एवं हकारस्य एकैकस्य यदि संयोगसंज्ञा स्यात् तदा हृधातोः संयोगादित्वं स्यात्। एवञ्च संयोगादिधातोः सद्भावात् ततः परस्य सीयुटः इडागमः स्यात्, संहृशीष्टा इति रूपं न स्यात्। यथा स्तरिशीष्टा इत्यत्र स्त्रूय आच्छादने इति धातोः तत्र संयोगादित्वात् लिङः इडागमकरणात् स्तरिशीष्टा इति रूपं भवति। एवमेव संहृशीष्टा इत्यत्रापि इडागमापत्तिः दोषः यदि एकैकस्य हलः संयोगसंज्ञा अभ्युपगम्येत। एवं एकैकस्य हलः संयोगसंज्ञायाम् अन्येपि दोषाः प्रदर्श्यन्ते। संह्रियते इत्यत्र दोषः प्रथमम् उच्यते। समित्युपसर्गपूर्वक हृहरणे इत्यस्मात् धातोः कर्मणि लकारे आत्मनेपद तप्रत्यये सार्वधातुके यक् इति सूत्रेण यक् प्रत्यये सं हृ या ते इति जाते रिंशय ग्लिंषु इति सूत्रेण धातोः रिङादेशे संह्रियते इति रूपं भवति। अत्र समित्युपसर्गे एकः मकारः हृधातौ एकः हकारः इति द्वौ हलौ वर्तेते। अत्र एकैकस्यापि हलः यदि संयोगसंज्ञा स्यात् तर्हि हकारस्यापि संयोगसंज्ञा स्यात्।
एवञ्च हकारस्य संयोगसंज्ञायां धातोः संयोगादित्वात् गुणोर्तिसंयोगाद्योः इति सूत्रेण धातोः गुणापत्तिः दोषः संहर्यते इति रूपं स्यात्। एवं एकैकस्य हलः संयोगसंज्ञायां दृषत् करोति समित् करोति इत्यादौ दोषः प्रदर्श्यते। तत्र दृषत् करोति इत्यत्र दृषत् शब्दे तकारः करोति शब्दे ककारः इति द्वौ हलौ वर्तेते। तयोः संयोगसंज्ञा अस्ति। तत्र एकैकस्यापि हलः यदि संयोगसंज्ञा स्यात् तर्हि तकारस्यापि संयोगसंज्ञा स्यात्। तकारस्य संयोगसंज्ञायां संयोगान्तस्य लोपः इति सूत्रेण तस्य लोपापत्तिः दोषः। एवं समित् करोति इत्यत्रापि संयोगान्तस्य लोपः इति सूत्रेण तकारस्य लोपापत्तिः दोषः। एवं एकैकस्य हलः संयोगसंज्ञायां शक्ता वस्ता इत्यत्र दोषः प्रदर्श्यते। तत्र शक्लुधातोः एवं वसधातोश्च तृच् प्रत्यये शक् तृ वस् तृ इत्यवस्थायां ककारः तकारश्च द्वौ हलौ वर्तेते। तत्र एकैकस्य हलः यदि संयोगसंज्ञा स्यात् तर्हि शक् तृ इत्यत्र ककारस्यापि संयोगसंज्ञा अस्ति। तस्य च तकाररूप झल्पर्कत्वात् स्कोस् संयोगाद्योरन्ते च इति सूत्रेण तस्य ककारस्य लोपः स्यात् यदि एकैकस्य हलः संयोगसंज्ञा अभ्युपगम्येत। एवमेव वस्ता इत्यत्र सकार तकारौ द्वौ हलौ वर्तेते। तयोः यदि एकैकस्यापि हलः संयोगसंज्ञा स्यात् तर्हि सकारस्यापि संयोगसंज्ञायां तस्य तकाररूप झल्पर्कत्वात् स्कोस् संयोगाद्योरन्ते च इति सूत्रेण लोपः स्यात्। वस्ता इति रूपं न सिद्ध्येत्। एवमेव एकैकस्य हलः संयोगसंज्ञायाम् अन्योपि दोषः उच्यते निर्यातः निर्वातः इत्यत्र संयोगादेरातो धातोर्यण्वतः इति सूत्रेण निष्ठातकारस्य नकारः स्यात्। तथा हि निरित्युपसर्गपूर्वक या धातोः वा धातोश्च निष्ठा इति सूत्रेण क्तप्रत्यये निर्याता निर्वाता इत्यवस्थायां तत्र रेफयकारौ रेफवकारौ च द्वौ हलौ वर्तेते। यदि एकैकस्य हलः संयोगसंज्ञा स्यात् तर्हि यकारस्य संयोगसंज्ञा वर्तते वकारस्यापि संयोगसंज्ञा वर्तते। एवञ्च या धातोः वा धातोश्च संयोगादित्वात् संयोगादेरातो धातोर्यण्वतः इति सूत्रेण निष्ठातकारस्य नकारः स्यात्। निर्यातः इति रूपं न सिद्ध्येत् निर्वातः इति रूपं न सिद्ध्येत्। एवं रीत्या सहग्रहणं कर्तव्यम्। अन्यथा एकैकस्य हलः संयोगसंज्ञा स्यात् एकैकस्य हलः संयोगसंज्ञायाम् एते दोषाः स्युः इति एतावत्पर्यन्तम् उक्तम्। एतावत्पर्यन्तं संयोगसंज्ञा विधायके अस्मिन् सूत्रे सहग्रहणं कर्तव्यम्। अन्यथा प्रत्येकं हलः संयोगसंज्ञा स्यात् इति आपत्तिः दत्ता। तस्याम् आपत्तौ केचन दोषाः प्रदर्शिताः। इदानीं प्रत्येकं हलः संयोगसंज्ञायाः सद्भावेपि न कोऽपि दोषः इति ते दोषाः ये उक्ताः ते वार्यन्ते। तत्र प्रथमतः निर्यायात् निर्वायात् इत्यत्र वान्यस्य संयोगादेः सूत्रेण एत्वम् आपादितम्। तत्र कथमित्युक्तौ रेफयकारयोः एवं रेफवकारयोः अत्र समावेशः अस्ति। तत्र प्रत्येकं हलः यकारस्य वकारस्य च संयोगसंज्ञायां वान्यस्य संयोगादेः सूत्रेण एत्वम् आपादितम्। परन्तु अत्र वान्यस्य संयोगादेः इति सूत्रे संयोगादेः इत्यत्र संयोगः आदिः यस्य सः संयोगादिः इति नैव उच्यते, किन्तु संयोगौ आदि यस्य सः इत्येव उच्यते। अत्र धातोः आदौ एक एव संयोगः यकारः अस्ति। संयोगयोः आदित्वं नास्ति। द्वौ संयोगौ
आदौ नस्तः अतः अत्र एत्वापत्तिः दोषः नास्ति। एवमेव तत्र किमुक्तं संहृषेष्टा इत्यत्र ऋतश्च संयोगादेः इति सूत्रेण इडागमापत्तिः दोषः उक्तः। तत्र स्तरिशिष्टा इत्यत्र स्त्रुयि आच्छादने इत्यस्मात् धातोः आशीर्लिङि सीयुटि सुटि तत्र यथा धातोः स्त्रुयि धातोः संयोगादित्वात् ऋतश्च संयोगादेः इति सूत्रेण इडागमः कृतः, एवं संहृषेष्टा इत्यत्रापि इडागमापत्तिः इति दोषः उक्तः। तत्रापि संयोगादेः इत्यत्र संयोगः आदिः यस्य सः इति नोच्यते, किन्तु संयोगौ आदि यस्य सः इत्येव उच्यते। अत्र द्वयोः संयोगयोः आदित्वाभावात् नैव दोषः। एवम् अत्र दृशत् करोति समित् करोति इत्यत्र एकैकस्य हलः संयोगसंज्ञायां दोषः आपादितः। तत्र तकार ककारौ द्वौ हलौ वर्तेते। तत्र एकैकस्य हलः संयोगसंज्ञायां तकारस्यापि संयोगसंज्ञा वर्तते इति कृत्वा तत्र संयोगान्तत्वात् दृशत् शब्दस्य संयोगान्तत्वात् संयोगान्तस्य लोपः इति सूत्रेण तकारस्य लोपापत्तिः दोषः। एवमेव समित् करोति इत्यत्र समित् शब्दस्य संयोगान्तत्वात् संयोगान्तस्य लोपः इति लोपापत्तिः दोषः। तद्दोषवारणाय संयोगान्तस्य लोपः इत्यत्र संयोगः अन्तः यस्य तत् संयोगान्तमिति नोच्यते, किन्तु संयोगौ अन्तौ यस्य तत् संयोगान्तम् इत्युच्यते। दृशत् शब्दे द्वयोः संयोगयोः अन्ते अभावात् नैव दोषः। एवमेव शक्ता वस्ता इत्यत्र प्रत्येकं हलः संयोगसंज्ञायां स्कोस् संयोगाद्योरन्ते च इति सूत्रेण ककारस्य शक्ता इत्यत्र ककारस्य वस्ता इत्यत्र सकारस्य च लोपापत्तिः दोषतया उक्ता। परन्तु तत्रापि संयोगौ आदि इति नोच्यते, किन्तु संयोगयोः आदि इत्युच्यते संयोगाद्योः इत्यत्र। अत्र संयोगयोः आदित्वं नास्ति, ककारस्य वा शक्ता इत्यत्र ककारस्य वा वस्ता इत्यत्र सकारस्य वा। अतः तत्रापि स्को संयोगाद्योरन्ते च इति लोपापत्तिः दोषः नास्ति। एवमेव निर्यातः निर्वातः इत्यत्र एकैकस्य हलः संयोगसंज्ञायां धातोः संयोगादित्वात् संयोगादेरातो धातोर्यण्वतः इति सूत्रेण निष्ठानत्वं स्यात् इति यः दोषः उक्तः सोऽपि दोषः नास्ति। कुतः इत्युक्तौ तत्र संयोगादेः इत्यत्र संयोगः आदिः यस्य सः इति नोच्यते, किन्तु संयोगौ आदि यस्य सः संयोगादिः इत्येव उच्यते। एवञ्च तत्र द्वयोः संयोगयोः धातोः आदौ अभावात्, यतः या धातोः आदौ एकः संयोग एव अस्ति यकारः, वा धातोः आदौ एक एव संयोगः अस्ति वकारः, अतः द्वयोः संयोगयोः आदौ अभावात् तत्रापि संयोगादेरातो धातोर्यण्वतः इति सूत्रेण निष्ठानत्वमपि न प्रसज्यते, न कोऽपि दोषः। एवञ्च सहग्रहणं प्रत्याख्यातं सहग्रहणाभावेपि न कोऽपि दोषः इति भाष्यकारैः उक्तम्। इतोपि सहग्रहणप्रत्याख्यानभाष्यम् एवं वर्तते। तत्र कथम् एकैकस्य संयोगसंज्ञा प्राप्नोति, एवं समुदायस्य कथं संयोगसंज्ञा प्राप्नोति इति एकं वारम् अस्माभिः आलोचनीयम्। तत्र प्रत्येकं वाक्यपरिसमाप्तिन्यायः वर्तते। तत्र उदाहरणं शास्त्रे वृद्धिरादैच् अदेङ्गुणः इत्यादि शास्त्रम्। वृद्धिरादैच् इति सूत्रेण या वृद्धिसंज्ञा विधीयते सा आकारस्य ऐकारस्य औकारस्य च प्रत्येकं भवति। एवम् अदेङ्गुणः इति सूत्रेण या गुणसंज्ञा विधीयते सा अकारस्य एकारस्य ओकारस्य च भवति। तत्र दृष्टान्तोऽपि लौकिकदृष्टान्तोऽपि वर्तते, सर्वे ब्राह्मणाः भोज्यन्ताम् इति। तत्र एकैकः ब्राह्मणः भोज्यते, एकैकः, तत्र प्रत्येकं वाक्यपरिसमाप्तिः अस्ति। एवं समुदाये वाक्यपरिसमाप्ति दृष्टान्तोऽपि लोके अस्ति।
गर्गाः शतं दण्ड्यन्ताम् इति। तत्र एकैकः गर्गः न दण्ड्यते, तत्र सर्वगर्गाणां समुदायात् एकं शतं दण्ड्यते। तत्र समुदाये वाक्यपरिसमाप्तिन्यायः वर्तते। एवञ्च प्रत्येकं वाक्यपरिसमाप्तिन्यायसद्भावेपि स्पष्टार्थं यदि वृद्धिरादैचिति सूत्रे एकैकं इति यद्युच्यते, एवं हलोनन्तरः संयोगः इति सूत्रेपि समुदाये वाक्यपरिसमाप्ति न्याय सद्भावेपि स्पष्टार्थं सहेति वक्तव्यम्। यदि ब्राह्मण भोजन न्यायस्य प्रसिद्धतरत्वम् आश्रित्य वृद्धिरादैचिति सूत्रे एकैकम् इति यदि नोच्यते, तदा गर्गशतदण्डन न्यायस्यापि प्रसिद्धतरत्वमाश्रित्य अस्मिन् संयोगसंज्ञा विधायक सूत्रेपि सहग्रहणं न कर्तव्यम्। एवञ्च सर्वथा सहग्रहणं प्रत्याख्यातमिति मन्तव्यम्। यत्र बहूनां हलाम् आनन्तर्यं वर्तते, तत्र बहूनामेव संयोगसंज्ञा भवति, अथवा द्वयोः संयोगसंज्ञा भवति इति विचारः इदानीं प्रस्तूयते। यदि बहूनाम् आनन्तर्ये बहूनामेव यदि संयोगसंज्ञा स्यात्, तर्हि समुदाये संयोगादिलोपो मस्जेः इति वार्तिकेन मस्ट् धातौ कश्चन दोषः प्रदर्श्यते। मंक्ता इत्यादि रूपासिद्धिः दोषः इत्युच्यते। तथा हि मस्ट् धातोः तृच् प्रत्यये मस्ज् तृ इति जाते मस्जिनशोर्झलि इति सूत्रेण नुमागमे, तस्य मिदचोन्त्यात् परः इति सूत्रेण अन्त्यादचः परत्वेन कुरुते मन सु जु तृ इति जाते। इदानीं बहूनां हलाम् आनन्तर्यम् अस्ति। नकार सकार जकाराणां समुदायः वर्तते। इदानीं बहूनां हलाम् आनन्तर्ये सति एतेषां बहूनामेव हलां नकार सकार जकाराणामेव हलां यदि संयोगसंज्ञा स्यात्, तर्हि सकारस्य संयोगादित्वाभावात् स्कोस् संयोगाद्योरन्ते च इति सूत्रेण तस्य लोपः न स्यात्। मंक्ता इति रूपं न स्यात्। यदि सकारस्य लोपः स्यात्, तर्हि मनुजु तृ इति जाते नकारस्य अनुस्वारे जकारस्य कुत्वे जस्त्वे अनन्तरं नकारस्य अनुस्वार परसवर्णयोः कृतयोः सुबादिकार्ये कृते मंक्ता इति रूपं सिद्ध्येत्। परन्तु बहूनामेव हलां संयोगसंज्ञायां नकारस्यैव संयोगादित्वमस्ति, सकारस्य संयोगादित्वं नास्ति। अतः झल् परकः यः तृचि तकारः झल् वर्तते, झल् परकः यः संयोगः इत्युक्तौ नकार सकार जकार समुदाय एव भवति, न तु सकार जकार समुदायः। अतः संयोगादित्वाभावात् तस्य लोपो न स्यात्। एवमेव निर्ग्लेयात् इति रूपासिद्धिरपि दोषः बहूनामेव संयोगसंज्ञायां। तथा हि निरित्युपसर्गपूर्वक ग्लै म्लै हर्षक्षये इत्यस्मात् धातोः प्रकृते ग्लै धातोः आदेश उपदेशेषिति इति सूत्रेण आत्वे ग्ला इति जाते। तत्र आशीर्लिङ्गि तिप्रत्यये इतश्चेत् इकारलोपे यासुडागमे निर्ग्लायातु इति जाते। अत्र रेफ गकार लकाराणां समुदायः वर्तते। एवं रीत्या बहूनां हलाम् आनन्तर्ये सति बहूनामेव संयोगसंज्ञा स्यात्। तर्हि किं भवति?
रेफ गकार लकाराणां समुदायस्यैव संयोगसंज्ञा स्यात्। गकार लकारयोः संयोगसंज्ञा न स्यात् अनयोः द्वयोः। एवञ्च धातोः संयोगादित्वाभावात् वान्यस्य संयोगादेः इति सूत्रेण एत्वं न स्यात् निर्ग्लेयात् इति रूपं न स्यात्। एवं रीत्या बहूनां हलाम् आनन्तर्ये बहूनामेव हलां संयोगसंज्ञायाम् एते दोषाः प्रदर्शिताः। एवं बहूनामेव हलां संयोगसंज्ञा यदि स्यात् तर्हि अन्येपि दोषाः इदानीं प्रदर्श्यन्ते। संस्वरिशिष्टा इत्यत्र ऋतश्च संयोगादेः सूत्रेण इडागमानुपपत्तिः दोषः। तथा हि समित्युपसर्गपूर्वक सुरुधातोः आशीर्लिङि आत्मनेपदत प्रत्यये सीयुडागमे सुडागमे सं स्वृ ई शीष्टा इति जाते वस्तुतः धातोः संयोगादित्वात् अत्र ऋतश्च संयोगादेः इति सूत्रेण सीयुटः इडागमे अर्थात् लिङः इडागमः। अत्र लिङः यः आगमः सीयुट् तस्य इडागमे संस्वरिशिष्ट गुणे संस्वरिशिष्टा इति रूपं भवति। परन्तु अत्र त्रयाणां हलां सन्निवेशः अस्ति। समित्युपसर्गे मकारः, धातौ सकारः वकारश्च। एतेषां त्रयाणां मकार सकार वकाराणां हलां सन्निवेशे बहूनामेव हलां यदि संयोगसंज्ञा स्यात् तर्हि मकार सकार वकाराणामेव संयोगसंज्ञा स्यात्, सकार वकारयोः संयोगसंज्ञा न स्यात्। एवञ्च धातोः संयोगादित्वाभावात् ऋतश्च संयोगादेः इति सूत्रेण इडागमः न स्यात्, संस्वरिशिष्टा इति रूपं न स्यात्। एवं संस्वर्यते इत्यत्र गुणोर्तिसंयोगाद्योः इति सूत्रेण गुणः न स्यात् यदि बहूनामेव हलां संयोगसंज्ञा स्यात्। तथा हि सम् इत्युपसर्गपूर्वक सुरुधातोः कर्मणि लकारे आत्मनेपदत प्रत्यये सार्वधातुके यक् इति सूत्रेण यक् प्रत्यये सं स्वृ या ते इति जाते गुणोर्तिसंयोगाद्योः इति सूत्रेण वस्तुतः धातोः संयोगादित्वात् गुणे संस्वर्यते इति रूपं भवति। परन्तु अत्र त्रयाणां हलां सन्निवेशः अस्ति। समित्युपसर्गे मकारः, धातौ सकार वकारौ। एवञ्च एतेषां त्रयाणां बहूनां मकार सकार वकाराणां हलां सन्निवेशे बहूनामेव यदि संयोगसंज्ञा स्यात् तर्हि सकार वकारयोः संयोगसंज्ञायाः अभावात् धातोः संयोगादित्वाभावात् गुणोर्तिसंयोगाद्योः इति सूत्रेण गुणो न स्यात्, संस्वर्यते इति रूपं न स्यात्। अयम् एको दोषः बहूनामेव हलां यदि संयोगसंज्ञा स्यात्। एवं बहूनामेव हलां यदि संयोगसंज्ञा स्यात् तर्हि गोमान् करोति इत्यादौ संयोगान्तलोपः न स्यात्। तथा हि गोमच्छब्दात् सुप्रत्यये तत्र उगितचामिति नुमागमे गोमन् तु सु इति जाते तत्र सुलोपे गोमन्त करोति इत्यवस्थायां त्रयाणां हलां सन्निवेशः अस्ति। नकार तकार ककाराः। एवं बहूनां हलां सन्निवेशे बहूनामेव यदि संयोगसंज्ञा स्यात् तर्हि नकार तकार ककाराणामेव संयोगसंज्ञा स्यात्, न तु नकार तकारयोः। एवञ्च तकारस्य संयोगान्तत्वाभावात् तत्र संयोगान्तस्य लोपः इति सूत्रेण संयोगान्तलोपः न स्यात्। गोमान् करोति इत्यादि रूपाणि न सिद्ध्येयुः। एवं निर्ग्लानः निर्म्लानः इत्यत्रापि संयोगादेरातोधातोर्यण्वतः इति सूत्रेण निष्ठानत्वं न स्यात्। ग्लै धातोः निष्ठा प्रत्यये अयं धातुः
निर् इत्युपसर्गपूर्वकः इति ध्यातव्यम् अस्माभिः। एवञ्च निर्ग्लाता इति स्थिते अत्रापि त्रयाणां हलां सन्निवेशः अस्ति। रेप गकार लकाराः तेषां समुदितानामेव संयोगसंज्ञा यदि स्यात्, द्वयोः संयोगसंज्ञा यदि न स्यात्, अर्थात् गकारलकारयोः यदि संयोगसंज्ञा न स्यात्, तदानीं धातोः संयोगादित्वाभावात् संयोगादेरातो धातोर्यण्वतः इति सूत्रेण निष्ठानत्वं न स्यात्, निर्ग्लानः इत्यादि रूपाणि न सिद्ध्येयुः। एवं रीत्या बहूनाम् आनन्तर्ये बहूनामेव हलां संयोगसंज्ञायाम् एते दोषाः प्रदर्शिताः। बहूनां हलाम् आनन्तर्ये बहूनामेव संयोगसंज्ञा यदि स्यात् तर्हि केचन दोषाः प्रदर्शिताः। तेषां दोषाणां वारणाय द्वयोः संयोगसंज्ञा अस्तु इति पक्षः इदानीम् अङ्गीक्रियते। यदि द्वयोः संयोगसंज्ञा अङ्गीक्रियते तर्हि मङ्क्ता मङ्क्तुम् इत्यादौ दोषः नास्ति। तथा हि मश्च धातोः तृच् प्रत्यये अथवा तुमुन् प्रत्यये मश्च तृ इति स्थिते मश्चिनसोर्झलि इति सूत्रेण नुमागमे मनसुजु तृ इति स्थिते तत्र त्रयाणां हलां सन्निवेशः अस्ति। नकार सकार जकाराः। तत्र नकार सकार जकाराणां सन्निवेशे नकार सकारयोः संयोगसंज्ञा भवति, एवं सकार जकारयोरपि संयोगसंज्ञा भवति। एवञ्च मस्जु तृ इत्यत्र झलि परे नाम तृच् प्रत्ययगत तकारे परे यः संयोगः इत्युक्तौ सकार जकार संयोगः, तस्य आदिः इत्युक्तौ सकारः भवति इति कृत्वा सकारस्य लोपः सिद्धो भवति, मङ्क्ता मङ्क्तुम् इत्यादि रूपाणि सिद्ध्यन्ति। एवञ्च द्वयोः संयोगसंज्ञा अस्तु इति पक्षः इदानीं स्वीकृतः। एवं रीत्या संस्वरिशिष्टा इत्यत्र पूर्वं ऋतश्च संयोगादेः इति सूत्रेण इडागमो न स्यात् इति यः दोषः उक्तः सोऽपि इदानीं वार्यते। तत्र मकार सकार वकाराणां सन्निवेशे मकार सकारयोः संयोगसंज्ञा भवति, एवं सकार वकारयोरपि संयोगसंज्ञा भवति। एवञ्च धातोः संयोगादित्वात् ऋतश्च संयोगादेः इति सूत्रेण सीयुटः इडागमः सिद्ध्यति, नाम लिङ्गः इडागमः सिद्ध्यति, संस्वरिशिष्टा इति रूपं सिद्ध्यति। एवं संस्वर्यते इत्यत्र पूर्वम् एकः दोषः उक्तः। तत्र मकार सकार वकाराणां सन्निवेशे तेषामेव संयोगसंज्ञायां धातोः संयोगादित्वाभावात् गुणोर्तिसंयोगाद्योः सूत्रेण गुणो न स्यात्, संस्वर्यते इति रूपं न स्यादिति। तत्र एवं परिहारः बहूनाम् आनन्तर्ये द्वयोः संयोगसंज्ञा अभ्युपगता। एवञ्च तत्र मकार सकारयोः संयोगसंज्ञा भवति, एवं सकार वकारयोरपि संयोगसंज्ञा भवति। तत्र सकार वकारयोः संयोगसंज्ञाम् आदाय धातोः संयोगादित्वात् गुणोर्तिसंयोगाद्योः इति सूत्रेण गुणो भवति, संस्वर्यते इति रूपं सिद्धं भवति। एवं गोमान् करोति यवमान् करोति इत्यादौ गोमन् तु कु इत्यवस्थायां नकार तकार ककाराणां यत्र सन्निवेशः तत्र नकार तकारयोः संयोगसंज्ञा भवति, एवं तकार ककारयोरपि संयोगसंज्ञा भवति, द्वयोः संयोगसंज्ञा भवति। तत्र नकार तकारयोः संयोगसंज्ञाम् आदाय संयोगान्तत्वात् संयोगान्तस्य लोपः इति सूत्रेण तकारस्य लोपः भवति, गोमान् करोति यवमान् करोति इत्यादि रूपाणि सिद्ध्यन्ति। एवमेव निर्ग्लानः निर्म्लानः इत्यत्र धातोः संयोगादित्वाभावात् तत्र निष्ठानत्वं न स्यादिति यः दोषः उक्तः सः दोषः द्वयोः संयोगसंज्ञायां वार्यते। तत्र रेफ गकार लकाराणां
त्रयाणां हलां सन्निवेशः अस्ति तत्र रेफ गकारयोः संयोगसंज्ञा भवति एवं गकार लकारयोरपि संयोगसंज्ञा भवति। तत्र गकार लकारयोः या संयोगसंज्ञा तामादाय धातोः संयोगादित्वात् संयोगादेरातो धातोर्यण्वतः इति सूत्रेण निष्ठानत्वे निर्ग्लानः इत्यादि रूपाणि सिद्ध्यन्ति। एवञ्च बहूनां हलां सन्निवेशे आनन्तर्ये द्वयोः संयोगः इति पक्षम् अभ्युपगम्य एते सर्वे दोषाः वारिताः। अनन्तरं हलोः संयोगसंज्ञा यदि अभ्युपगम्येत तर्हि द्विर्वचनं न सिद्ध्येत् इति दोषः आपाद्यते। तत्र इन्दिद्रीषति इत्यत्र दोषः उच्यते। इन्द्रम् आत्मनः इच्छति इत्यर्थे इन्द्रियति इति रूपं भवति। स्वपात्मनः क्यचु इति सूत्रेण इन्द्रशब्दात् क्यच् प्रत्यये इन्द्रियति इति रूपं भवति। एवम् इन्द्रियधातोः इच्छार्थे सन् प्रत्यये इन्दिद्रीयषति इति रूपं भवति। इन्द्रिया सा इति स्थिते तत्र सनः इडागमे इन्द्रिया इसा इति जाते अतो लोपः इति सूत्रेण अकारलोपे तत्र संयोगः इति सूत्रेण द्विशब्दस्य द्वित्वे हलादिशेषः इति सूत्रेण हलादिशेषे इन्दिद्रीषति इति रूपं भवति। परन्तु बहूनां हलाम् आनन्तर्ये द्वयोः संयोगसंज्ञा यद्युच्यते तत्र इन्द्री इत्यत्र नकार दकारयोः संयोगसंज्ञा अस्ति, दकार रेफयोः संयोगसंज्ञा अस्ति। एवञ्च संयोगादित्वं नकारस्य संयोगादित्वं दकारस्य च। एवञ्च नन्द्रा संयोगादयः इति सूत्रेण निषेधात् कथं द्वित्वं सिद्ध्येत् इति प्रश्नः वर्तते। तत्र इदं समाधानवार्तिकं वर्तते न वा अज्विधेः इति। अज्विधेः अयं दोषः नास्ति इत्यर्थः। तत्र नन्द्रा संयोगादयः इत्यत्र अजादेर्द्वितीयस्य इति सूत्रात् अजादेः इति पदं वर्तते। आदेः अचः परे ये नकार दकार रेफाः ते न द्विरुच्यन्ते इत्यर्थः। अत्र इन्द्री इत्यत्र इकारः अच् इकार रूप अच् परः यः वर्णः नकारः सः न द्विरुच्येत तस्य द्विरुक्तिः न भवति। परन्तु द्विशब्दः यः अस्ति तस्य द्विरुक्तौ तस्य द्विर्वचने बाधकं किमपि नास्ति। कुतः? तत्रत्य दकारस्य अच्परकत्वाभावात्। अतः इन्द्रियधातोः सन्प्रत्यये द्विशब्दस्य द्वित्वसत्त्वे द्वित्वकार्ये न कापि क्षतिः इति कृत्वा द्विशब्दस्य द्वित्वे इन्दिद्रीषति इति रूपं सिद्ध्यति। एवं रीत्या द्वयोः संयोगसंज्ञायां न काप्यनुपपत्तिः।